हरिओम एंड वेलकम टू ऑल द डिवाइन लेट अस बिगिन अवर टू डेज गीता विद प्राथना नमो भगवते ओम नमो भगवते वासुदेवाय ओम नमो भगवते वसुदेवाय गु्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात्परब्रह्म तस्मै श्री श्रीगुरवे नमः ॐ श्री सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः Hari Om Welcome to all the Divine Atma Jyotis again. Today we will learn 1.392, 1.40, and 1.41. Let us begin now. You will be hearing Padma Ji's voice, and after that, uh, my voice repeating. You also please repeat along with my voice. कथम कथम न नेय ज्ञेय अस्मा अस्मा पापा पापा अस्मा अस्मा निवर्तिवर्ति कुल क्षय क्षयृत कृतम दोषम दोषम प्रपश्यद्भिहि प्रपश्यद्भिहि जनार्दन जनार्दन कथम न ज्ञेयमस्माभिहि कथम न पापादस्मान् निवर्त पापादस्मान्निवर्तितुम् कुलक्षयकृतम् दोषम् कुलक्षयकृतं दोषम् प्रपश्यद्भिर्जनार्दन प्रपश्यद्भिर्जनार्दन कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कथम् न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतम् दोषम् प्रपश्यद्भिर्जनार्दन कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कथं न नेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषम् प्रपश्यद्भिर्जनार्दन in सी our relatives ಆದರೂ ಓ ಜನಾರ್ದನ ನಮ್ಮ ಬಂಧುಗಳನ್ನು ಕೊಳ್ಳುವುದು ಘೋರ ಅಪರಾಧ ಎಂಬುದು ಸ್ಪಷ್ಟವಾಗಿ ಕಂಡ ಮೇಲೂ ನಾವು ಈ ಪಾಪದಿಂದ ಏಕೆ ವಿಮುಖರಾಗಬಾರದು कुला, शाये, शाये, प्रानश्यंति, प्रानश्यंति, कुलधर्मा हा, कुलधर्मा हा, सनातना हा, सनातना हा, धर्मे, धर्मे, नष्टे, नष्टे, कुलम्, कुलम्, कृत्सनम्, कृत्सनम्, अधर्मा अधर्मः अभिभवति अभिभवति उत उत कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् धर्मे नष्टे कुलं कृत्स्नम् अधर्मोभि भवत्युत कुलक्षये प्रणश्यन्ति कुलधर्मासनातनाः

क्षये प्रणश्यन्ति कुलधर्मासनातनाः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोभि कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नश्च ಇನ್ವಾಲ್ವೀಜನ್ ರಾಜವಂಶವು ನಾಶವಾದಾಗ ಅದರ ಸಂಪ್ರದಾಯಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಕುಟುಂಬದ ಉಳಿದವರು ಅಧರ್ಮದಲ್ಲಿ अधर्म अधर्म अभिभवात अभिभवात कृष्ण कृष्ण प्रदुष्यन्ति प्रदुष्यन्ति कुल कुल स्त्रियः स्त्रीषु स्त्रीषु दुष्टा दुष्टा वाष्य जायते जायते वर्ण वर्ण संक कृष्ण। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्न संकरह। जायते वर्णशङ्करः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः विमेन फैमिली बिकम इमार इमारो वर्षि विष्णु दुर्गुण प्राधात कुटुब महिंग ಅನೈತಿಕರಾಗುತ್ತಾರೆ ಮತ್ತು ಸ್ತ್ರೀಯರ ಅನೈತಿಕತೆಯಿಂದ ಓ ವೃಷ್ಣಿಯ ವಂಶ ವಂಶಸ್ಥನೇ ಬೇಡದ ಸಂತತಿಯು ಹುಟ್ಟುತ್ತದೆ ಇಲ್ಲಿ ವೃಷ್ಣಿ ಎಂದರೆ ಶ್ರೀ ವಿಷ್ಣುವಿನ ಆರಾಧಕರು पद्मा जी विसोमा सद्गम तमसोम ज्योतिर्गमय मृत्योर्मा अमृतम गमय ओम शांति शांति शान्तिः मूकं करोति वाचालम् पङ्गुम् लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु हरि ओम तत्सत श्री गुरुभ्यो नमः सर्वं श्री कृष्णार्पणमस्तु थैंक यू एवरीवन फॉर जॉइनिंग टुडे हरि ओम थैंक यू ऑल हरि ओम धन्यवाद हरि ओम थैंक यू वेरी मच